सर्वोदय कन्या विद्यालय नरेलायाम् अध्यापनकार्यं कुर्वती अस्मि प्रवक्तृरूपेण, संस्कृतप्रवक्तृरूपेण। इतोपि अधिकं किं वदानि, सर्वप्रथमं तु ये अपि संस्कृतज्ञाः अत्र आगताः सन्ति तेषां पुनरपि हार्दं हार्दं सुस्वागतम्। एकेन श्लोकेन आरम्भे एव सरस्वती वन्दनया कक्षायाः आरम्भं कुर्मः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता तस्यै नमस्तस्यै नमो नमः। माँ सरस्वती के वंदनों में चरणों में नमन करते हैं, उनका वंदन करते हैं कि हमारी ये कक्षा सुचारू रूप से चले, कोई व्यवधान न आए, न तो उसके लिए हम प्रार्थना करते हैं माँ सरस्वती से। प्रार्थयामहे वयं सर्वे। इतोपि यतोहि कक्षायं संस्कृत संभाषणस्य वर्तते। संस्कृत संभाषणं यदा नाम आयाति तर्हि अनेके तु एवं वदन्ति यत् इदानीमपि संस्कृत संभाषणस्य सर्वप्रथमं तु किम् आवश्यकता वर्तते इत्यपि मनसि आयाति। यदा हिंदी माध्यमेन पाठनीयं, यतोहि वयं प्रायशः कक्षायां हिंदी माध्यमेन पाठयामः अपि, तर्हि किं संस्कृत संभाषणस्य आवश्यकता वर्तते। इतोपि अहं सर्वप्रथमं केवलम् एतद् ज्ञातुम् इच्छामि, किं पूर्णतया संस्कृतमाध्यमेन चलेत् अथवा मध्ये हिंदी प्रयोगः अपि स्यादिति अहं ज्ञातुम् इच्छामि। और इतोपि यतोहि संस्कृत संभाषणस्य कक्षा इयं, तर्हि संभाषणे तु एकेन कार्यं न चलति, अतः भवतां सर्वेषां सहयोगः निश्चितरूपेण अपेक्षते एव। तर्हि अहं सर्वप्रथमं तु एतदेव ज्ञातुम् इच्छामि, किं कक्षा सम्पूर्णरूपेण संस्कृतेन चलेत् अथवा मध्ये हिंदी प्रयोगः भवति चेत् सौकर्यं भवति इति। यदि संस्कृत संभाषणस्य कक्षा इयं वर्तते तर्हि निश्चयेन संस्कृतमाध्यमेनैव प्रचलति चेत् सम्यक् इति मम विचारः अस्ति। अन्येषां हाँ जी जी, वयमपि अन्येषामपि ज्ञातुम् इच्छामः। अन्ये अपि यदि वदेयुः चेत् अस्माकं कृते, यतोहि कतिचन जनानां कृते अत्र अधिक क्लेशः तु न स्यादेव इति अहं संस्कृतमाध्यमेनैव स्यात् कक्षा। हाँ जी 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 जी, निश्चयेन। तर्हि अत्र सर्वप्रथमं तु मम परिचयः तु जातः एव अस्ति। अहम् इदानीं आरम्भे वक्तुम् इच्छामि यत् संस्कृतसम्भाषणं किमर्थं, का आवश्यकता इति अस्माकं बुद्धौ आयाति। तर्हि को विचारः अत्र भवतां, किं चिन्तयन्ति, का आवश्यकता अस्ति संस्कृतसम्भाषणे, संस्कृतसम्भाषणस्य का आवश्यकता अस्ति इति भवत्सु काचित् कश्चित् वा वक्तुं शक्नुवन्ति? जी, संस्कृत संभाषणं किमर्थं, का आवश्यकता? यतोहि बहवः तु अद्य बहिरेवं वदन्ति यत् संस्कृतम् इदानीं कः वदति, कथं वयं वदामः, केन सह वदामः। तर्हि अहं ज्ञातुम् इच्छामि यत् संस्कृत संभाषणं किमर्थम् आवश्यकं वर्तते। भाष्यते इति भाषा, कापि भाषा तदैव भाषा भवितुमर्हति यदा तां भाषां भाषन्तः जनाः वर्तन्ते। संस्कृतभाषां मृतभाषां केचन वदन्ति स्म कतिचित् वर्षपूर्वं। तत् किमर्थं, यतोहि कथयन्ति स्म एतस्य सम्भाषकाः न सन्ति। यदि वयं संस्कृतभाषायाः संस्कृतमातुः सेवां कर्तुम् उद्यताः स्म तर्हि सर्वप्रथमा सेवा इयमेव अस्ति यत् वयं संस्कृतसम्भाषणं कुर्मः। अतः संस्कृतसम्भाषणं भाषायाः सुरक्षायै, भाषायाः सेवायै प्रथमं सोपानम्। ओम। निश्चयेन बहु शोभनं नीतीश महोदयः। निश्चयेन महोदयेन बहु सम्यक् उक्तं यत् भाषा तु भाषणादेव, न केवलं संस्कृतसेवायै संस्कृतरक्षायै वा, अस्माकं रक्षायै अपि संस्कृतसम्भाषणम् आवश्यकं वर्तते इति न केवलं मे मतम्, इति तु सर्वेषामेव मतं स्यादेव। अन्यच्च संस्कृतकक्षायाः स्तरवर्धनार्थमपि संस्कृतसम्भाषणम् अपेक्षते निश्चयेन।
कथं स्तरः वर्धिष्यते यदि संस्कृतेन सम्भाषणमेव कक्षायां न भवति। इदानीम् अनेकेषां मनसि प्रश्नाः स्युः, यत् भवती संस्कृतं वदति सम्यगस्ति, वयं पुरतः संस्कृतशिक्षकाः, वयं कथं संस्कृतं वदामः? अस्माकं पुरतः तु बालाः सन्ति, ये हिन्दीमपि शुद्धतया न वदन्ति, तर्हि कथं संस्कृतेन सम्भाषणं स्यादिति प्रायशः अस्ति एषः प्रश्नः अपि अनेकेषां मनसि। सर्वप्रथमं तु एतद् वक्तुम् इच्छामि, एषा आभासीयकक्षा वर्तते, आभासीयपटले वयं स्मः। अतः सर्वेषां मुखानि मम समक्षे न सन्ति। मुखाभावे कथं इंटरेक्शन भवति इति क्लिष्टं तु अस्ति, परं वयम् अत्र पूर्णप्रयासं स्वकीयं कुर्मः, सर्वे अपि प्रयासं कुर्मः। पुनरपि कक्षायां वयं कथं किं कुर्मः, कथं किं कक्षायां सम्भाषणं शक्यते वा? जी, किं कक्षायां सम्भाषणं शक्यते? यथा मम विचारः अत्र अस्ति यत् कक्षायां निश्चयेन सम्भाषणं शक्यते। आरम्भः कुतश्चित् तु स्यादेव। तर्हि आरम्भः कुतः स्यात्? संस्कृत सम्भाषणस्य। यतोहि यदि अहं साक्षात् कक्षायां गत्वा एवं सम्भाषणं करोमि चेत् मम बालाः तु भयभीताः भविष्यन्ति। अरे महोदय तु न जाने कुतः आगता अस्ति, एलियन् अस्ति वा? प्रायशः एतादृशं मतं स्यात्। तर्हि किं करणीयम्? एतन्निमित्तं वयं संस्कृतसम्भाषणस्य अभ्यासस्य आरम्भं कुर्मः लघु लघु वाक्यैः। यथा यदा बालकाः कक्षायाम् आगच्छन्ति तर्हि ते संस्कृतेनैव पृच्छेयुः, अथवा ते जलं पातुं गन्तुम् इच्छन्ति, अथवा लघुशङ्कार्थं गन्तुम् इच्छन्ति, अथवा यदापि ते भवतीं भवन्तं वा मिलन्ति चेत् ते किं वदन्ति? गुड् मार्निङ्ग् इति वदन्ति, अथवा सुप्रभातं, सुमध्याह्नम् इत्यादिकं किमपि वदन्ति। एते सन्ति केचन लघु लघु बिन्दवः, यैः अस्माकं कक्षायाः आरम्भः भवितुं शक्नोति, यत्र वयं संस्कृतसम्भाषणस्य आरम्भं कर्तुं शक्नुमः इति मे मतम्। अन्ये अपि विचाराः भवत्पक्षतः यदि आगच्छन्ति चेत् अस्माकं कृते लाभाय भवन्ति, सर्वेषां कृते। किम् अन्यः अपि कश्चन स्वकीयं मतम् अत्र स्थापयितुम् इच्छति यत् वयं किं कर्तुं शक्नुमः, कक्षायां कथं संस्कृतसम्भाषणं भवितुं शक्नोति? इतोपि अन्येषां कृते अपि मे प्रार्थना वर्तते यद् अत्र एतद् निश्चितं भवतां कृते नास्ति यत् भवद्भिः संस्कृतेनैव वाच्यम्। यतोहि मया अत्र संस्कृतसम्भाषणे बाधाः काः सन्ति तद् विषयकं वार्तालापः अपि विषयकः करणीयः अस्ति। अतः भवन्तः हिन्दी माध्यमेन अपि स्वमतं स्थापयितुं शक्नुवन्ति। भवतां हार्दं सुस्वागतं व्यवहरामि। जी, प्रायशः अन्यः अपि कश्चन किमपि वक्तुम् इच्छति? मैम इत्युक् अहं वक्तुम् इच्छामि यत् जी जी कक्षायां यदि प्रायशः षष्ठकक्षातः संस्कृतम् आरब्धं भवति, संस्कृतस्य पठनं पाठनं चेत् ये बालाः सन्ति ते तान् वयं शिक्षितुं शक्नुमः। लघु लघु वाक्यानि अथवा यथा भवत्या उक्तमेव यत् ते लघुशङ्कार्थं गन्तुम् इच्छन्ति, जलं पातुं गन्तुम् इच्छन्ति, अथवा कुतश्चित् अपि गन्तुम् इच्छन्ति, अथवा शुभ मध्याह्नं सुप्रभातम् इति लघु लघु वाक्यानां प्रयोगं गृहे कथं वै अहं जलं पातुम् इच्छामि, जलं ददातु, भवान् कथम् अस्ति, भवती कथम् अस्ति, अन्यत् आत्मपरिचयः इति माध्यमेन संस्कृत सम्भाषणस्य प्रशिक्षणं आरब्धं कर्तुं शक्यते। जी जी, धन्यवाद वेदांशु महोदयाः। जी, निश्चयेन वयम् आरम्भं तु कर्तुं शक्नुमः। इदानीं संस्कृतसम्भाषणे बाधाः काः सन्ति इति अपि अस्माकं कृते एकः प्रश्नः अस्ति। एतदपि यत् संस्कृतसम्भाषणे बाधाः काः सन्ति। जी, भवन्तः किं चिन्तयन्ति यत् संस्कृतसम्भाषणे काः बाधाः सन्ति? अस्तु, अहमेकं वाक्यं संस्कृतसम्भाषणे जी प्रथमा जी जी बाधा अस्ति यत् जी, परिवेशस्य अभावः अस्ति। कापि निश्चयेन बहु भाषा यदि वयं तस्याः भाषायाः परिवेशे स्थित्वा तस्य शिक्षणं कुर्मः चेत् सा भाषा सरलतया हृदयङ्गता भवति अस्माकं। यदि तस्याः भाषायाः परिवेशः नास्ति, इत्युक्ते वातावरणं नास्ति, कश्चित् न वदति, भाषाभाषणं भवति, तेन एव शिक्षणं भवति,
तस्य वातावरणं गृहे तु भवितुं शक्नोति न, यतोहि पितरौ संस्कृतं जानीतः न वा इति न जानाति कश्चित्। परं कक्षायां परिवेशः वातावरणं वा निर्मातुं शक्यते। ओ, यदा भवत्या उक्तं यत् शनैः शनैः एवं न सद्यः गत्वा एव संस्कृतस्य वाचनं प्रारब्धं, न, शनैः शनैः ते अनेन काठिन्यं नानुभवेयुः। यत् सरला सरला इति बहु कठिना भाषा अस्ति, न, बहु सरला भाषा अस्ति इति मनसि यत् तेषां भयः अस्ति, यः भयः अस्ति सः पूर्वम् अपसारणीयः अस्ति। ओम्। जी, निश्चयेन धन्यवाद नीतीश महोदय। ओ समीचीनम् उक्तं। प्रथमं कारणमस्ति यतोहि अस्माकं गृहे तु वातावरणं नास्ति। अस्माकं कृते उपयुक्तवातावरणस्य अभावः अस्ति यत् संस्कृतस्य, यतोहि पश्यन्तु, यथा एकः लघुबालकः अस्ति, एकः बालकः प्रायशः वर्षद्वयं यावत् पूर्णतया केवलं श्रवणाभ्यासं करोति, केवलं श्रवणाभ्यासं करोति। अनन्तरं सः कतिचन शब्दैः वाक्यैः वा व्यवहारं करोति। आरम्भे सः रोटी इति वक्तुं न जानाति, सः ओति इत्यादिकं, पानी इति न वक्तुं जानाति, मम इति वदति। परं वयं कदापि एतद् न वदामः, तम् एतद् न वदामः यत् भवान् अशुद्धं वदति, शुद्धं वदतु। कदाचित् एवं वदामः वा? निश्चयेन नैव। वयं कदापि एवं न वदामः। तर्हि अस्माकं संस्कृतसम्भाषणे अपि एषः व्यवहारः अपेक्षते। प्रथमं तु संस्कृतसम्भाषणाय वातावरणनिर्माणं स्यात्, यतोहि एषा प्रथमा बाधा अस्ति अस्माकं कृते, बालकानां कृते वा अस्माकं कृते वा। संस्कृतसम्भाषणाय उपयुक्तवातावरणमेव नास्ति, तर्हि केन निर्मातव्यम्? निश्चयेन अस्माभिरेव निर्मातव्यम्। तत्रापि यथा मया उक्तं यत् एतस्य अत्र मुख्यकारणम् इतोपि एकं वर्तते। अहमेव तत् कारणं वदामि, तदस्ति अशुद्धिभयम्। अशुद्धिभयम्। अरे, अहं तु शिक्षकः, अहं तु शिक्षिका, यदि अशुद्धि भविष्यति चेत् किमपि न। संस्कृते भवान् एतत् यदि चिन्तयिष्यति यत् बाधा, यदि किमपि अशुद्धि भवति, अशुद्धि मत्पक्षतः भवति चेत् अन्यः किं चिन्तयिष्यति, कश्चित् किं चिन्तयिष्यति, तर्हि यदि एतत् चिन्तनमस्ति चेत् अस्माकं क्लेशाय, तदा तु संस्कृतसम्भाषणं भवितुमेव न शक्नोति। यतोहि साक्षात् एकः द्विवर्षीयः बालः, अथवा चिन्तयन्तु एकः बालः जातः, सः 5 वर्षाणि यावत् सम्यक् श्रवणं कृतवान्, सः सम्यक् श्रवणं कृतवान्, सः बहु किमपि अधीतवान् अपि। परं यदि 5 वर्षानन्तरं कश्चन वदति, अरे यद् भवान् वदतु, हिन्दी एव वदतु, आङ्ग्लं वा, सः आरम्भे एव शुद्धरूपेण हिन्दी अथवा आङ्ग्लं यत्किमपि किं वक्तुं शक्नोति सः? निश्चयेन नैव। तत्कृते शुद्धं कर्तुम् अशुद्धिं कुर्वन्तु भो। एषः एकः मन्त्ररूपेण चिन्तयन्तु यत् शुद्धं कर्तुं पूर्वम् अशुद्धिं कुर्वन्तु। यावत् अशुद्धिरेव न भविष्यति तावत् कथं शुद्धं भविष्यति? साक्षात् कदाचित् एवम् अभवत् वा यत् कश्चन रोटिका निर्माणं ज्ञातुम् इच्छति, तर्हि किं भवति? आरम्भे एव डैरेक्ट् गोल् रोटिका निर्मीयते वा? निश्चयेन नैव। तत्रापि अभ्यासः अपेक्षते। कश्चन पुरुषाः अपि शिक्षकमित्राणि अत्र सन्ति, बहवः महिलाः सन्ति, ते रोटिका उदाहरणेन ज्ञास्यन्ति। अन्ये च ये शिक्षकाः सन्ति अत्र, किं भ्रातरः, कदाचित् एवं भवति वा यद् द्विचक्रिका चालनम् अस्माभिः पठितं यत् एवं चालनीयम्, एवं चालनीयम्, एवं चालनीयम्, अनन्तरं किं डैरेक्ट् द्विचक्रिका चालनं भवति वा? निश्चयेन नैव। एतदेव कारणं यत् संस्कृतसम्भाषणे अपि बहवः विद्वांसः एतादृशाः सन्ति, ये यदि अनुवादे ते उपविशेयुः चेत् वयं तु बहु पृष्ठतः स्युः, बहु पृष्ठताः वयं स्मः। परं यदा सम्भाषणस्य वार्ता आगच्छति, ते तथा मौनं तिष्ठन्ति, यतोहि अभ्यासः एव न सन्ति। बालकाः सन्ति अस्ति, यतोहि सा तत्र भ्रमिष्यति, यतोहि अनुवादमाध्यमेन तेन शिक्षितमस्ति। तर्हि अत्र एषा अपि एका प्रमुखा बाधा अस्ति। इत्युक्ते बाधाद्वयम् अस्माभिः
चर्चितं। प्रथमा तु उपयुक्तवातावरणस्य अभ्यासः अभावः, द्वितीयम् अशुद्धिभयम्। किम् अत्र अन्यदपि किमपि कारणं चिन्त्यते वा भवद्भिः? एतदहं श्रोतुम् इच्छामि। किमत्र किं चिन्तयन्ति भवन्तः? का बाधा अस्ति अन्या? जी, अन्यः कश्चित् यदि वक्तुम् इच्छति? रुच्या अभावः। जी जी जी, धन्यवाद महोदय। नवावली महोदयेन उक्तमस्ति रुच्याभावः अस्ति। रुच्याभावः निश्चयेन, रुचि अभावः यदि भविष्यति चेत् कथं कश्चन संस्कृतसम्भाषणे इतो सम्भाषणं कर्तुं मह्यं न, यदा मया आरम्भे, अहं प्रायशः शास्त्री द्वितीयवर्षे आसम्, यदा मया प्रथमवारं कश्चन जनः श्रुतः आसीत् संस्कृतसम्भाषणरतः, मया चिन्तितं किं संस्कृतसम्भाषणं शक्यते वा? किम् अहमपि कदापि संस्कृतं वक्तुं पारयिष्यामि वा? अनन्तरं जिज्ञासा जाता, अनन्तरं रुचिः अपि जाता। विना रुचिं निश्चयेन संस्कृतसम्भाषणं नैव शक्यते। बहु समीचीनं महोदयेन उक्तम्। इतोपि एका अपरा बाधा अस्ति, अभ्यासस्य अभावः। अभ्यासस्य अभावः अपि एका बाधा अस्ति। तत्रापि यद्यपि यत् अस्माभिः सर्वप्रथमं विचारितम् आसीत्, उपयुक्तवातावरणस्य अभावः एव कारणं वर्तते, परम् एषापि एका समस्या वर्तते। इदानीं मया पूर्वमेव उक्तं यत् किं श्रवणाभावे, यदा श्रवणमेव नास्ति किं भाषणं शक्यते? निश्चयेन नैव। तर्हि अस्माभिरपि श्रवणाभ्यासः करणीयः। यदा अस्माकं श्रवणाभ्यासः भविष्यति, वयं किमपि वक्तुं पारयामः। और इतोपि अस्माकं कक्षायाः अस्माकं या कक्षा वर्तते तस्याः स्तरवर्धनाय अस्माभिर् श्रवणाभ्यासः बालकानां कृते कारणीयः अपि इति अस्माकं दायित्वं वर्तते। अनन्तरं पाठनस्य गतिर्भवितुं शक्नोति, अनन्तरं च लेखनम् आयाति। परं संस्कृतशिक्षणे वयं किं कुर्मः? अस्माकम् आरम्भः भवति पठनात् कक्षा यदा आरम्भः भवति तदा कथं वयम् एतद् वक्तुं शक्नुमः यत् बालाः संस्कृतं न वदन्ति अथवा शिक्षकाः संस्कृतं न वदन्ति? यतोहि एषा तु अस्माकं चिन्तनसरणी एव नास्ति यत् तत्र श्रवणाभ्यासः अपेक्षते, भाषणाभ्यासः वा अपेक्षते। अतः एतानि यानि 4 कोशलानि सन्ति भाषायाः, तेषां क्रमेण एव पालनं करणीयं। तदैव वयम् एकस्याः भाषायाः वर्णनं कर्तुं शक्नुमः इत्यस्ति मे विचारः। इदानीम् अस्माभिः समस्याः तु विचारिताः, परम् एतस्याः किं समाधानम् एतस्याः भवितुं शक्नोति? एतस्याः समस्यायाः समाधानं किं भवितुं शक्नोति? भवन्तः किं चिन्तयन्ति? यथा सर्वप्रथमा समस्या अस्ति अस्माकम् उपयुक्तवातावरणस्य अभावः। तर्हि वातावरणनिर्माणं शक्यते वा? कक्षायां तु महोदयेन उक्तं, नीतीश महोदयेन अपि उक्तं, इतोपि वेदांशु महोदयेन अपि उक्तं यत् कक्षायां तु वातावरणनिर्माणं लघु लघु वाक्यैः भवितुं शक्नोति। परं केवलं कक्षायां वातावरणनिर्माणेन किम् अस्माकं शिक्षकाणामपि तत्र गतिः भवितुं शक्नोति? अथवा अन्यः कश्चित् उपायः भवद्भिः चिन्तितः? अहं ज्ञातुम् इच्छामि। अत्र केवलं संस्कृतम् इति नास्ति, अन्ये अपि वक्तुम् इच्छन्ति चेत् वक्तुं शक्नुवन्ति। यतोहि यदि वयम् एवं चिन्तयामः यत् सर्वे तु संस्कृतेन वदन्ति, अहं हिन्द्या वदामि चेत् वरं नास्ति इति न चिन्तनीयं। यतोहि लज्जा तु अस्माकं सर्वतो मुख्या बाधा अस्ति, तर्हि सा तु त्यक्तव्या एव निश्चयेन। अन्ये अपि वदेयुः। अन्यः कश्चन वक्तुम् इच्छति? किं कर्तुं शक्यते एतस्याः समस्याः? जी, अन्यत् एतत् कर्तुं शक्यते यत् एतत् तु अस्ति एव कक्षायां लघु लघु वाक्यानां प्रयोगः क्रियते चेत्, अन्यत् रुचि सर्वप्रथमस्तु एतदेव अस्ति यत् रुचि उत्पादनीया भविष्यति। यदि रुचि उत्पद्यते, पुनः बालकाः डिजिटल् माध्यमेन यूट्यूब् उपरि किमपि एवं लघु लघु वाक्यानां प्रयोगः, एतत् वीडियो इत्याख्यम् ऑडियो इति निर्माय
निर्माप्य पातुं शक्यते। अन्यत् तत्र बालका रुचि स्वरुच्यनुसारं तत्र पश्येयुः। अन्यत् यतोहि यदा द्रक्ष्यन्ति चेत् दृश्यश्रव्यमाध्यमेन संस्कृतस्य शिक्षणम् अन्यत् अभ्यासः अपि भविष्यति। यथा वयं चलचित्रं पश्यामः, आङ्ग्लीयं चलचित्रं पश्यामः, अन्या भाषायाः चलचित्रं पश्यामः चेत् शनैः शनैः तस्याः भाषायाः लघु लघु वाक्यान् वयं शनैः शनैः शिक्षामः। अन्यत् डायलाग् इति वदन्ति संवादः, लघु लघु संवादान् प्रशिक्ष्य तत् उच्चारयितुं शक्नुमः। एवमेव संस्कृतस्य अपि यदि बालकः यूट्यूब् माध्यमेन अथवा अन्यत् डिजिटल् माध्यमेन तेषां दृश्य जी निर्माणं भविष्यति। जी धन्यवाद वेदांशु महोदय। निश्चयेन वेदांशु महोदयेन इदानीमेव एकः उपायः अस्माकं पुरतः स्थापितः यत् डिजिटल् माध्यमेन वयं वातावरणनिर्माणं कर्तुं शक्नुमः। निश्चयेन भवन्तः इदानीं शृण्वन्ति यत् कश्चन अस्ति, सः आङ्ग्लं शिक्षयितुम् इच्छति, पठितुम् इच्छति, वक्तुम् इच्छति वा, तर्हि सः किं करोति? सः तस्य बहु लघु लघु चलचित्राणि पश्यति यूट्यूब् माध्यमेन। तत्र बहवः कक्षाः सन्ति। किम् अस्माकम् अत्र प्रश्नाः स्युः, किं संस्कृतस्य अपि एतादृश्यः कक्षाः सन्ति वा? तर्हि अहम् अत्र वक्तुम् इच्छामि, पश्यन्तु अत्र ये नीतीश महोदयः अस्ति, वेदांशु महोदयः अस्ति अथवा अजय महोदयाः सन्ति, ते सर्वे अपि संस्कृतसम्भाषणाः सन्ति। अहं तेभ्यः एव ज्ञातुम् इच्छामि यत् किं तैः विनाभ्यासेन एतत् कृतम् अथवा एतस्य अभ्यासः कृतः अस्ति। अहं ज्ञातुम् इच्छामि। जी नीतीश महोदय। वयम् अहं तु गुरुकुले पठितवान्। तत्र प्रायः 10 वर्षाणि तत्र नियमः अस्ति, कश्चित् हिन्दी भाषाम् अन्यां वा काञ्चित् भाषां न वक्तुं शक्नोति। बहु शोभः। तत्र कठोरतया अयं नियमः परिपाल्यते। यदि कश्चित् आरम्भे यः छात्रः आगच्छति तस्मै 2 मासौ संस्कृतसम्भाषणाय प्रदीयते। तदनन्तरं यदि कश्चित् हिन्दी भाषां वदति तर्हि तत्र दण्डस्य प्रावधानं भवति। दण्ड इत्युक्ते एवं नास्ति अद्य भोजने अयम् उत्थाय स्थास्यति प्रारम्भे, अथवा जी जी अद्य अस्मै क्रीडासमये क्रीडितुं न लप्स्यते इत्येवं जी जी विधानं भवति स्म। तेन बालकाः शीघ्रम् अवगच्छन्ति, तदर्थं प्रयासं कुर्वन्ति स्म। जी जी धन्यवाद नीतीश महोदय। इत्युक्ते दण्ड अथवा पुरस्कारः एतैः माध्यमैः किं मम अत्र ध्वनिः जी अजय महोदयः वक्तुमिच्छन्ति। आम् जी सर्वेभ्यः पुनः प्रणामाः। एतत्तु सत्यमेव। यदि वयम् अभ्यासं कर्तुम् इच्छामः चेत् अनेकानि उपकरणानि सन्ति अस्माकं सविधे। यथा अत्र इदानीं नीतीश महोदयेन गुरुकुलस्य उदाहरणं दत्तमस्ति। अहं स्वस्य वदामि चेत् अहं शास्त्री उपाधिं प्राप्तवान् आसं, परञ्च अहं संस्कृतसम्भाषणं न जानामि स्म एव। यदा अहं शिक्षाशास्त्रीत्युपाधिं प्राप्तुम् अहं भोपालं गतवान्, तत्र मया सर्वप्रथमं कश्चन जनः दृष्टः आसीत् यः संस्कृतसम्भाषणशीलः। अनन्तरं मया तत्र प्रयासः कृतः। संस्कृतभारती इति नाम्ना विश्वविख्याता संस्था अस्ति, तत्र अहं तस्य संवादशालाद्वयम् इदानीं चलति। तर्हि तत्र अभ्यासः कृतः। 14 दिनानां तेषां शिबिरं भवति। तत्र गत्वा तत्र अहोरात्रं संस्कृतमेव भवति सर्वत्र तत्र। तर्हि तत्र अभ्यासः कृतः। इतोपि अनन्तरम् आगत्य पुनः सहपाठिभिः सह अन्यैः तत्र ये मित्राणि भवन्ति तैः सह अपि सम्भाषणस्य अभ्यासः कृतः चेत् तेनैव सर्वं जातमस्ति। इदानीं तु इतोपि कार्यं सरलं जातमस्ति डिजिटल् युगेऽस्मिन्। इदानीं यद् राष्ट्रीयसंस्कृतसंस्थानमस्ति तस्य तेन यत् अनौपचारिकं शिक्षणं प्रदीयते तत् डिजिटल् माध्यमेनापि उपलब्धमस्ति। यदि यूट्यूब् उपरि वयं संस्कृत टीचिंग अथवा संस्कृतसम्भाषण इत्यादि किमपि लिखित्वा पश्यामः तर्हि संस्थानस्य 6 कक्षाः सन्ति। तत्र 6 परिमिताः कक्षाः तत्र सन्ति। प्रायशः 30 35 40 निमेषानाम् एका कक्षा अस्ति। यदि वयं तां कक्षां वयं
स्वीकुर्मः, पश्यामः, स्वयम् अभ्यासं कुर्मः। एतद् इदानीं टैब् अपि अस्ति अस्माकं सर्वेषां सविधे। तर्हि प्रतिसप्ताहं वयं तथा कर्तुं शक्नुमः यत् कक्षायामपि वयं छात्रेभ्यः अपि प्रशिक्षणं दातुं शक्नुमः। तर्हि बहुविधसाधनानि सन्ति। एकम् इतोपि मम सविधे अस्ति। यदि कोऽपि नास्ति अस्माकं सविधे येन सह वयं वार्तालापं कर्तुं शक्नुमः, तर्हि वृक्षाः सन्ति, पादपाः सन्ति। वयं तैः सह वार्तालापं कर्तुं शक्नुमः, तेऽपि सजीवाः एव। तर्हि एवं प्रकारेण वयं बहुविध उपकरणानि सन्ति अस्माकं सविधे। एतानि आन्लैन् शिबिराणि अपि आयोज्यन्ते। तर्हि यदि वयम् इच्छामः चेत् अवश्यं वयम् अभ्यासं कर्तुं शक्नुमः इत्येव। जी धन्यवाद अजय महोदय। जी वेदांशु महोदयः अपि अत्र सन्ति। आं महोदय, मम शिक्षा अपि गुरुकुलादेव अभूत् चेत् आबाल्यात् एव तत्र संस्कृतस्य अभ्यासः कार्यते। नीतीश महोदय अन्यत् अहम् एकस्मिन्नेव गुरुकुले पठितौ स्व। शोभनम्। तर्हि तु सौभाग्यं भवतोः। इतोपि इदानीं किमर्थं मया नीतीश महोदयाः पृष्टाः, अजय महोदयाः पृष्टाः, किमर्थं पृष्टाः? किं भवन्तः जानन्ति? यतोहि न कोऽपि एतादृशः यः विनाभ्यासं वक्तुं शक्नुयात्, न कोऽपि एतादृशः। अतः सर्वैः केवलम् आरम्भः करणीयः, तदनन्तरं स्वयमेव मुखे भाषा भविष्यति। अतः हेजिटेशन् तु न भवेदेव। मया किमर्थं लज्जा शब्दस्य प्रयोगः न कृतः? यतोहि अस्माकं कृते एषा समस्या भवति। बहुवारं शब्दाः अत्र कः शब्दः भविष्यति इत्येव बुद्धौ न आयाति। तर्हि किं त्यक्तव्यं? मम एका सखी आसीत्। यदा संस्कृतसम्भाषणम् आरब्धं तर्हि सा किं वदति स्म, हटतु। यद्यपि हटतु शब्दः एव नास्ति, परं तु इति योजितम् इति तु समीचीनं। लोटलकारस्य प्रयोगः तु कृतः। हटतु इति उक्तम्, अपसरतु अपि आगमिष्यति। इत्युक्ते पुनरपि तदेव वदामि यत् अशुद्धिं कुर्वन्तु, शुद्धं कर्तुं। यावत् भवन्तः अशुद्धिं न करिष्यन्ति तावत् शुद्धस्य अपेक्षामपि न कुर्वन्तु इत्येव मे मतिः, इति मे विचारः। इतोपि अजय महोदयेन बहु उत्तमः एकः सुझाव दत्तम्, एकः उपायः दत्तः। कः उपायः? यत् अस्माकं निकषा एव वृक्षाः स्युः। किं वयं तैः सह वार्तां कर्तुं शक्नुमः? यदि भवत्सु कतिचन वदिष्यन्ति यत् अस्माकं निकषा तु वृक्षाः न सन्ति, परम् अस्माकं परं मित्रम् अस्माकं पार्श्वे अस्ति। अस्माकं परं मित्रं भवन्तः जानन्ति वा? कः सः? कश्चन वदति वा? कः सः? निश्चयेन मम परं मित्रम् अहमेव। अहं स्वकीयविषये स्वबुद्धौ यत्किमपि चिन्तयामि, यदि अहं संस्कृतेन चिन्तयामि चेत् मम वार्ता मया सह एव संस्कृतेन शक्यते। अरे कविता, भवती अद्य तत्र आगता, अरे भवत्या एतत् तु सम्यक् न कृतं, भवती अद्य एतत् चिन्तितवती। यथा वयं बहुवारं बालकान् कृते वदामः यत् भवन्तः रात्रौ चिन्तनं कुर्वन्तु, तर्हि वयमपि एतत् कर्तुं शक्नुमः यत् वयं रात्रौ यत् चिन्तनं भवति तत् किं संस्कृतेन कर्तुं शक्नुमः। एकः विषयः। अपरश्च विषयः यत् वयं यूट्यूब् उपरि किं लिखित्वा सर्च् कुर्मः येन वयं संस्कृतकक्षानाम् एड्रेस् जानीमः। तन्निमित्तं महोदयाः इति जानन्तु भवन्तः यत् राष्ट्रीयसंस्कृतसंस्थानस्य 6 परिमितकक्षाः तत्र सन्ति, यूट्यूब् उपरि सन्ति। संस्कृत भारती द्वारा अपि संस्कृत संभाषणस्य कक्षाः ऑनलाइन आयोज्यन्ते। तर्हि अस्माकं कृते बहवः अवसराः सन्ति। परं तत्र आवश्यकता अस्ति रुचि। सर्वप्रथमं तत्र रुचिः अपेक्षते। किं भवन्तः संस्कृतं वक्तुम् इच्छन्ति? किं संस्कृतं वक्तुं शक्यते? तत्र वार्तालापः संस्कृतेन भवितुं शक्यते वा इत्येव अस्माभिः पूर्वं तु स्वमनसा प्रष्टव्यम्।
किम् अहं किम् इच्छामि, अहं संस्कृतं वक्तुम् इच्छामि वा, तद् अपेक्षते। तर्हि इदानीम् अस्माभिः समस्याः विचारिताः, तस्याः तासां समस्यानां समाधानानि च विचारितानि। इदानीं वयमपि शून्यात् आरम्भं कुर्मः। इदानीं मम नाम कविता, मम नाम कविता, भवतः नाम किम्? मम नाम कविता, भवतः नाम किम्? मम नाम कविता, भवतः नाम किम्? इदानीम् अहम् उत्तरं श्रोतुम् इच्छामि। मम नाम नवाब अली अस्ति। बहु शोभनं, भवतः नाम नवाब अली। मम नाम कविता, भवत्याः नाम किम्? भवत्याः नाम किम्? मम नाम श्वेता। बहु शोभनं श्वेता महोदया, भवत्याः नाम श्वेता। मम नाम कविता। इदानीम् अहं स्वकीयं परिचयं यच्छन्ती अस्मि। मम नाम पूर्वमेव प्रार्थनां करोमि, यतोहि एवं तु सम्भाषणकक्षा साक्षात् भवति, साक्षात् विधिना भवति इति। परं यतोहि वयम् इदानीम् आभासीयपटले स्म, अतः अस्माकं कक्षा आभासीया अस्ति, अतः विधिरपि किञ्चित् परिवर्तिता अस्ति। मम नाम कविता, मम नाम कविता। अहम् एका शिक्षिका अस्मि, अहम् एका शिक्षिका अस्मि। मह्यं संस्कृतसम्भाषणं रोचते। मम नाम कविता, अहम् एका शिक्षिका अस्मि। मह्यं संस्कृतसम्भाषणं रोचते। इदानीम् अहं भवद्भ्यः श्रोतुमिच्छामि, स्वकीयं परिचयं कृपया यच्छन्तु। इतोपि लज्जामत्र त्यजन्तु। अशुद्धि भवति चेत् बहुवरम्, अशुद्धि भवितव्या। यावत् अशुद्धिर्न भविष्यति तावत् कथं शुद्धं भविष्यति इति। अतः अहम् इदानीं प्रार्थये यत् भवन्तः एकः अत्र वदेत्। जी। मम नाम नीतीशः। अहं देहल्यां संस्कृताध्यापकत्वेन कार्यं कुर्वन् अस्मि। इतः पूर्वम् अहं दिल्ली विश्वविद्यालयस्य संस्कृतविभागे शोधच्छात्रत्वेनापि अवर्तम्। बहु शोभनं नीतीश महोदयाः। इदानीम् अग्रे कश्चन आगच्छति। मम नाम अरुणः। म- मम नाम मम नाम अरुणः। अहं देहल्यां शिक्षकः अस्मि। इतः पूर्वम् अहम् आगरानगरे शिक्षकः आसम्। बहु शोभनं। भवते किं रोचते अरुण महोदय? भवते किं मह्यं रोचते? संस्कृतं रोचते। जी, बहु शोभनं मह्यं महोदयाय। संस्कृतं रोचते। जी जी, बहु शोभनम् अरुण महोदयाः, धन्यवादाः। महोदयाय संस्कृतं रोचते। इदानीं वयम् अग्रे सर्तुम् इच्छामः। अन्यः? मम मम नाम नाम जी, वदतु, वेदांशु। भवती वदतु, भवती वदतु, सा वदन् अस्ति। उपमा महोदया। मम नाम उपमा रायः अस्ति। अहम् एका शिक्षिका अस्मि। इदानीं शोधकार्यमपि प्रचलति विश्वविद्यालये। बहु शोभनम्। मह्यं संस्कृतविषयस्य अध्यापन बहु रोचते। जी, बहु उत्तमम्। अध्ययनम् अध्यापनं च रोचते, शोभनं। जी महोदय। मम नाम धन्यवादः। वेदांशुः। अहं साम्प्रतं प्रवक्तृरूपेण देहल्यां कार्यरतोऽस्मि। इतः पूर्वम् अहं टीजीटी पदे कार्यरतः आसम्। अन्यत् अहं मम शिक्षा जवाहरलाल नेहरू विश्वविद्यालये आरब्धम्। वयं श्रोतुमिच्छामः, महोदयाय किं रोचते? संस्कृतं तु रोचते एव, अन्यत् किं रोचते? मह्यं गीतानि रोचन्ते। अहं गीतानि शृणोमि। गायन्ति अपि महोदयाः हाँ, अथवा कदापि शृण्वन्ति एव?
नहीं, शृणोमि, गायामि अपि, परं किञ्चित् कदापि कदापि। जी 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 जी, बहु शोभनं महोदय। जी, स्वागतम् अन्येषाम्। मम नाम संदीप कुमारः। अहं शिक्षकः अस्मि। मह्यं संस्कृतसम्भाषणं रोचते। बहु शोभनं महोदय। जी, मम नाम आदित्यकुमारः। अहं दिल्लीनगर्यां शिक्षकः अस्मि। अध्ययनं च रोचते। बहु शोभनम् आदित्य महोदय। जी, नवीनपन्तमहाभागाः अपि वदन्ति स्म। मम नाम डॉक्टर स्वाति शर्मा अस्ति। अहं स्वागतम्। दिल्लीनगरे विद्यालये प्रवक्त्री अस्मि। पूर्वे अहं शोधछात्रा आसीत्। मम शिक्षा राजस्थान विश्वविद्यालयतः अभवत्। मह्यं संस्कृतपठनं, पाठनं, लेखनं च रोचते। बहु शोभनं। बहु बहु धन्यवादाः। जी, जी, अन्ये अपि वदन्ति, वयं श्रोतुमिच्छामः। मम नाम रिंकू कुमारः। अहम् अध्यापनकार्ये सह लखनऊ विश्वविद्यालयस्य संस्कृतविभागे शोधछात्रः अस्मि। बहु शोभनं महोदयाः। अन्यः, अन्याः रुचिः याः अस्माकं सन्ति ताः अपि अत्र वक्तव्याः। मम नाम मंजुला अस्ति। अहं दिल्लीनगर्या शिक्षिका अस्मि। मह्यं संस्कृतभाषणं रोचते। बहु शोभनं महोदये। सुस्वागतम् अन्येषामपि। मम नाम थोड़ा प्रॉब्लम आ रही है। यस, मम नाम मधु अस्ति। अध्ययनम् अध्यापनं रोचते। अहं जिला विद्यालये मयूरविहार पाठयामि। उद्याने पादपान् आरोपयामि। प्रकृतिं विशेषं रोचते मह्यम्। बहु शोभनं। सुस्वागतं महोदय, महोदये सुस्वागतम्। धन्यवाद। जी, अपरा वा काचित्? ये इदानीं यावत् अवशिष्टाः सन्ति ते अपि कृपया वदेयुः। यतोहि एषा कक्षा अस्मदीया इदानीं समाप्तिं प्रति गच्छति। ये अवशिष्टाः सन्ति कृपया वदन्तु। हरि ओम, मम नाम जी, अलका। अहं दिल्ल्यां पीजीटी शिक्षिका अस्मि। मह्यं क्रीडा रोचते। क्रीडा मध्ये बेसिक बॉल, बैडमिंटन इत्यादयः। बहु शोभनम् अलका महोदये। नाम दिनेश चंदः। जी, सुस्वागतं दिनेश महोदयाः। जी, पद्मावाक। अहं मॉडल टाउन स्कूले पाठयामि। मह्यं रुचि संस्कृतभाषायाः संवर्धने अध्यापने च अस्ति। बहु शोभनं महोदय, बहु शोभनम्। अन्यः कश्चित् ये नमो इदानीं नमः। यावत्। जी, नमो नमः। मम नाम मीरा। अहं डीडीए फ्लैट्स कालकाजी दिल्लीनगरे शिक्षिका अस्ति। मम
संस्कृत संभाषणं रोचते। बहु शोभनं, बहु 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 स्वागतं च। अपरः अपरा वा? हरि ओम। नमो नमः मैम। हरि ओम। जी जी, सत्यानंद महाभागाः वदन्ति। प्रायशः बैकग्राउंड नॉइस अस्ति इति। अन्यः अन्यः कश्चित् वदति वा? प्रायशः बैकग्राउंड नॉइस अस्ति। सत्यानंद महाभागाः कृपया यदि भवन्तः म्यूट कुर्वन्ति चेत् हेलो जी। जी नमो नमः। हाँ जी, नमो जी नमः मैम। जी, नमो नमः। जी मैम। मैम, मम नाम नवाब अली और दिल्ली विश्वविद्यालय से हंसराज महाविद्यालयात् स्नातक कक्षा उत्तीर्णः। तत्पश्चात श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठात् बीएड अर्थात शिक्षा शास्त्री इति कक्षा उत्तीर्णः। तत्पश्चात दिल्ली विश्वविद्यालय से स्नातकोत्तर कक्षा उत्तीर्णः। इदानीं समये अहं मयूर विहार क्षेत्रे शिक्षकः अस्मि। पुनरपि सुस्वागतं भवतः। इदानीम् अस्माभिः अत्र बहु चर्चा परिचर्चा कृता। इदानीम् अहम् एतत् श्रोतुम् इच्छामि, एतत् ज्ञातुम् इच्छामि, किम् अस्माकम् इदानीं कः विचारः अस्ति, किं मतम् अस्माकं वर्तते, यत् किं कर्तुं शक्यते, किम् अस्माकं रेजोल्यूशन् भवति न, प्रतिज्ञा। अद्य आरभ्य, इदानीम् आरभ्य अस्माकं काचित् प्रतिज्ञा वर्तते वा? अहम् एतत् ज्ञातुम् इच्छामि, यतोहि अस्माभिः बहुवारं रेसोल्यूशन् स्वीकृतमस्ति। यदहं चायं न पास्यामि, अहं बहु चायं पिबामि, इदानीम् अहं चायं न पास्यामि, अथवा दिवसे एकं चायं पास्यामि, अथवा बहुविधं यत्किमपि वयं बहुविधां प्रतिज्ञां कुर्मः। तर्हि अद्य आरभ्य मम प्रतिज्ञा यत् दिवसे 1 घण्टापर्यन्तं मया संस्कृतेन वक्तव्यमेव। दिवसे 1 घण्टापर्यन्तं मया संस्कृतेन वक्तव्यमेव। रात्रौ भवेद् वा, कार्याने यदा अहं कार्यानं चालयित्वा विद्यालयं गच्छामि, मार्गे भवेत् वा, ईश्वरेण सह वार्तालापे भवेत् वा, अथवा मया सह वार्तालापे भवेत्, परं मया संस्कृतेन निश्चयेन 1 घण्टा यावत्, 1 होरा यावत् वक्तव्यम् इति मे प्रतिज्ञा। किं भवन्तः अपि किमपि चिन्तयन्ति एतादृशम्, अथवा अहमेव चिन्तयामि? इतोपि अत्र वेदांशु महोदयः अस्ति, ते बहु सम्यक्तया, इत्युक्ते किम् उच्यते, लच्छेदार संस्कृतम् इति वदन्ति। नीतीश महोदयः सन्ति, बहु शोभनं, बहु उत्तमतया संस्कृतं वदन्ति। परम् इदानीम् अहम् अन्यान् प्रार्थये, ये एतत् चिन्तयन्ति यत् ते संस्कृतं वक्तुं न इच्छन्ति, अहं तान् प्रार्थये यत् ते अत्र वदेयुः, यत् ते किं चिन्तयन्ति, इदानीं ते किं करिष्यन्ति, किं ते संस्कृतं वदिष्यन्ति, इतोपि अत्र वक्तव्यं, निसङ्कोचं वक्तव्यम्। अत्र भवद्भिः एतद् न चिन्तनीयं यत् अत्र तु शिक्षकाः सन्ति, किं चिन्तयिष्यन्ति, यदत्र अशुद्धिः भवेदेव। सुस्वागतम् अशुद्धीनां। तर्हि अहम् इदानीं भवतां मतं ज्ञातुम् इच्छामि, किं चिन्तयन्ति भवन्तः? मतं ज्ञातुम् इच्छामि। जी, अजय महोदय वदन्ति वा? जी महोदये, भवत्या यावत् उत्तमतया सर्वे प्रतिभागिनः प्रेरिताः। अहं चिन्तयामि सर्वे तेषां सर्वेषां मनस्सु अस्ति यत् इदानीम् आरभ्य वयमपि संस्कृतसम्भाषणविषये स्वसङ्कोचं त्यजामः। इतोपि कक्षाः गत्वा अपि वयं तत्रापि संस्कृतसम्भाषण वातावरणनिर्माणं कुर्मः इत्यपि तेषां चिन्तनं स्यात्। तर्हि इदानीं समयः
दशनिमेषानां तदेव अस्ति। तर्हि तदनन्तरं वयं पुनः एतां सरणिम् अग्रे सारयितुं शक्नुमः। जी महोदय। जी जी इदानीं पुनरपि 10 निमेषानन्तरं 5 निमेषस्य अस्ति ब्रेक् अथवा 10 निमेषस्य अस्ति महोदय, ज्ञातुमिच्छामि। 5 निमेषस्य एव अस्ति। हा जी जी 5 निमेषानन्तरं तर्हि मित्राणि 5 निमेषानन्तरं पुनर्मिलामः। तावत् शुभं भूयात्। धन्यवादः। एतेनैव लिङ्क् माध्यमेन पुनरपि जोइन् कुर्मः। प्रगति महोदय अस्ति अत्र। जी प्रगति जी आपसे निवेदन है कि आप अभी शायद 5 निमेष का ही 5 मिनट का ही ब्रेक रहेगा मैम। प्रगति जी अत्र न दृश्यते। अस्ति अत्र महोदया तु अस्ति, परं प्रायशः ध्वनि न श्रूयते इति प्रतीयते। चिन्ता नास्ति। वयं सर्वे इदानीं पुनः लीव् कृत्वा जलमादिकं पीत्वा पुनः 5 निमेषेषु पुनः मिलामः। लीव् कर्तुं शक्नुमः वयं सर्वे। मैंने तो